श्रीगुरुपादुकास्तोत्रम्। अथ श्रीगुरुपादुकास्तोत्रं। श्रीगुरुपादुकाभ्यां नमः। आद्यादिभीतिद्वयपञ्चिकाभ्यां संसारतापत्रयशामिकाभ्यां धर्मादिमोक्षान्तपृमर्थदाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां। कामादिवैरिव्रजदाहिकाभ्यां विवेकवैराग्यधृतिप्रदाभ्यां मोक्षप्रदाभ्यां मुहुरार्चिताभ्यां नमो नमः श्रीगुरुपादुकाभ्यां। काषायवस्त्राङ्कितकान्तियुग्म्यां रुद्राक्षदण्डादिविभूषिताभ्यां वेदोक्तधर्मोद्धरणोरताभ्यां नमो नमः श्रीगुरुपादुकाभ्यां। गङ्गादितीर्थैरवनेचिताभ्याम् अनन्यभक्त्यार्चितपुष्पवद्भ्यां नीराजिताभ्यां घृतदीपजालैः नमो नमः श्रीगुरुपादुकाभ्याम्। अनन्यभक्तोद्धरणे दृढाभ्यां जाम्बूनदार्थोत्सवपूजिताभ्यां सदा स्मरणभक्तमनोहराभ्यां नमो नमः श्रीगुरुपादुकाभ्याम्। इति गणेशशास्त्रीहलदीपूरविरचितं श्रीगुरुपादुकास्तोत्रं सम्पूर्णम्।